ॐ नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कपाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डीचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेस्तु रणप्रिये उमेशाकम्बरीश्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुति महापुण्ये ब्रह्मण्ये जातवेदसे जम्बूकटकचैत्युष्ये नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभवती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रार्दित्यविवर्धिनी भूतिर्भूतिमतां साङ्ख्ये विवीक्षसे सिद्धचारणः। य इदं पठते स्तोत्रं कल्यगुत्थाय मानवः यक्षरक्षः पिशाचोभ्यो न भयं विद्यते सदा न चापि रिपवस्तेभ्यः सर्पाध्याये च दंष्टिनः न भयं विद्यते तस्य सदा राजकुलादपि विवादे जयमाप्नोति बद्धो मुच्येद्बन्धनात् दुर्गं तरति चावश्यं तथा चौर्यैर्विमुच्यते संग्रामे विजये नित्यं लक्ष्मीं प्राप्नोति केवलाम् आरोग्यबलसम्पन्नो जीवेत् वर्षशतं तथा। ॐ नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कपाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डीचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेस्तु रणप्रिये उमेशाकम्बरीश्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुति महापुण्ये ब्रह्मण्ये जातवेदसे जम्बूकटकचैत्युष्ये नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभवती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रार्दित्यविवर्धिनी भूतिर्भूतिमतां साङ्ख्ये विवीक्षसे सिद्धचारणः। य इदं पठते स्तोत्रं कल्यगुत्थाय मानवः यक्षरक्षः पिशाचोभ्यो न भयं विद्यते सदा न चापि रिपवस्तेभ्यः सर्पाध्याये च दंष्टिनः न भयं विद्यते तस्य सदा राजकुलादपि विवादे जयमाप्नोति बद्धो मुच्येद्बन्धनात् दुर्गं तरति चावश्यं तथा चौर्यैर्विमुच्यते संग्रामे विजये नित्यं लक्ष्मीं प्राप्नोति केवलाम् आरोग्यबलसम्पन्नो जीवेत् वर्षशतं तथा। ॐ नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कपाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डीचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेस्तु रणप्रिये उमेशाकम्बरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुति महापुण्ये ब्रह्मण्ये जातवेदसे जम्बूकटकचैत्युष्ये नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकार स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभवती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रार्दित्यविवर्धिनी भूतिर्भूतिमतां साङ्ख्ये विवीक्षसे सिद्धचारुणे। य इदं पठते स्तोत्रं कल्यगुत्थाय मानवः यक्षरक्षः पिशाचोभ्यो न भयं विद्यते सदा न चापि रिपवस्तेभ्यः सर्पाध्याये च दंष्टिनः न भयं विद्यते तस्य सदा राजकुलादपि विवादे जयमाप्नोति बद्धो मुच्येद्बन्धनात् दुर्गं तरति चावश्यं तथा चौर्यैर्विमुच्यते। संग्रामे विजये नित्यं लक्ष्मीं प्राप्नोति केवलाम् आरोग्यबलसम्पन्नो जीवेद् वर्षशतं तथा। ॐ नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कपाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डीचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराली विजये जये शिखिपिञ्छध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गखेटधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेस्तु रणप्रिये उमेशाकम्बरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुति महापुण्ये ब्रह्मण्ये जातवेदसे जम्बूकटकचैत्युष्ये नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकार स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाद्रणाजिरे। कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीः श्रीस्तथैव च सन्ध्या प्रभवती चैव सावित्री जननी तथा तुष्टिः पुष्टिर्धृतिर्दीप्तिश्चन्द्रार्दित्यविवर्धिनी भूतिर्भूतिमतां साङ्ख्ये विवीक्षसे सिद्धचारुणे। य इदं पठते स्तोत्रं कल्यगुत्थाय मानवः यक्षरक्षः पिशाचोभ्यो न भयं विद्यते सदा न चापि रिपवस्तेभ्यः सर्पाध्याये च दंष्टिनः न भयं विद्यते तस्य सदा राजकुलादपि विवादे जयमाप्नोति बद्धो मुच्येद्बन्धनात् दुर्गं तरति चावश्यं तथा चौर्यैर्विमुच्यते। संग्रामे विजये नित्यं लक्ष्मीं प्राप्नोति केवलाम् आरोग्यबलसम्पन्नो जीवेद् वर्षशतं तथा।